श्रीकामाक्षीस्तोत्रम् ब्रह्मकृतं ब्रह्मोवाच जय देवी जगन्मातर्जय त्रिपुरसुन्दरी जय श्रीनाथसहजे जय श्री सर्वमङ्गले जय श्री करुणारासे जय शृङ्गारनायिके जय जयेधिकसिद्धेसि जय योगीन्द्रवन्दिते जय जय जगदम्ब्य नित्यरूपे जय जय सन्नुतलोकसौख्यदात्री जय जय हिमशैलकीर्तनीये जय जय शङ्कर कामवामनेत्री जगन्जन्मस्थितिध्वंस विधानानुग्रहान्मुः या करोति स्वसङ्कल्पात् तस्यै देव्यै नमो नमः वर्णाश्रमाणां साङ्कर्यकारिणा पापिनो जनान् निहन्त्याद्यातितीक्ष्णास्त्रैस्तस्यै देव्यै नमो नमः नागमैश्च न वेदैश्च न शास्त्रैर्न च योगिभिः वेद्या या च स्वसंवेद्या तस्यै देव्यै नमो नमः रहस्याम्नाय वेदान्तैस्तत्त्वविद्भिर्मुनीश्वरैः परं ब्रह्मेति आख्याता तस्यै देव्यै नमो नमः हृदयस्थापि सर्वेषां यानकेनापि दृश्यते सूक्ष्मविज्ञानरूपायै तस्यै देव्यै नमो नमः ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः यद्ध्यानैकपरा नित्यं तस्यै देव्यै नमो नमः यच्चरणभक्त इन्द्राद्या यदाज्ञामेव बिभ्रति साम्राज्य सम्पदीशायै तस्यै देव्यै नमो नमः वेदानि श्वसितं यस्य वीक्षितं भूतपञ्चकं स्मृतं चराचरं विश्वं तस्यै देव्यै नमो नमः सहस्रशीर्षभोगीन्द्रो रत्रिं तु यदाज्ञया दत्ते सर्वजनाधारां तस्यै देव्यै नमो नमः जलत्यग्निस्तपत्यर्को वातो वाति यदाज्ञया ज्ञानशक्तिस्वरूपायै तस्यै देव्यै नमो नमः पञ्चविंशतितत्त्वानि मायाकञ्चुकपञ्चकं यन्मयं मुनयः प्राहुस्तस्यै देव्यै नमो नमः शिवशक्तीश्वराश्चैव शुद्धबोधः सदाशिवः यदुन्मेषविभेदाः स्युस्तस्यै न देव्यै नमो नमः गुरुन्मन्त्रो देवता च तथा प्राणाश्च पञ्चधा या विराजचिद्रूपा तस्यै देव्यै नमो नमः सर्वात्मनामन्तरात्मा परमानन्दरूपिणी श्रीविद्येति स्मृता यातु तस्यै देव्यै नमो नमः दर्शनानि च सर्वाणि यदङ्गानि विदुर्बुधाः तत्तन्नियमयूपायै तस्यै देव्यै नमो नमः या भाति सर्वलोकेषु मणिमन्त्रौ सदात्मना तत्त्वोपदेशरूपायै तस्यै देव्यै नमो नमः देशकालपदार्थात्मा यद्यद्वस्तु यथा तथा तत्तद्रूपेण या भाति तस्यै देव्यै नमो नमः हे प्रतिभटाकारा कल्याणा गुणशालिनी विश्वोत्तीर्णेति चाख्याता तस्यै देव्यै नमो नमः इति स्तुत्वा महादेवीं धाता लोकपितामहः भूयो भूयो नमस्कृत्य सहसा शरणं गतः इति श्री ब्रह्मकृत श्रीकामाक्षीस्तोत्रं सम्पूर्णम्।